श्रीपितृस्तोत्रम् जाबालिरुवाच गुरून्वद महाभाग वेदव्यास जगद्गुरु गुरूणां तारतम्यञ्च कस्मात् किं फलमुच्यते माता पिता गुरुश्रेयान् ज्येष्ठभ्राता पितामह श्वशुरो मातुलश्चैव तथा मातामहः स्मृतः पितुर्ज्येष्ठो कनिष्ठश्च भ्राता ज्येष्ठ निजस्वसा पितुश्वशा जनन्याश्च स्वशा गुरुजना स्मृता पत्न्यः पितामहादीना तथैव गुरवः स्मृताः एतेषु हि पिता श्रेयान् गुरुरेव महागुरुः पिता धर्मः पिता स्वर्गः पिता हि परमं तपः पितरि प्रीतिमापन्ने प्रीयन्ते सर्वदेवता पिता यस्य क्वचित् दृष्टो न तस्य कस्यचिद् गतिः जपो दानं तपो होमः स्नानं तीर्थक्रियाविधिः अनुतापः पितुस्तीव्रं विषं दहति यं सुतं जपादिविफलं तत्र दक्षित्यजीववत् पित्तार्थे पुण्यकर्माणि कुर्यात् सर्वाणि सत्सुतः तेनाननुमतोऽप्येवं कुर्वन्नेवावशीदते यत्नातो पितरं यस्तु यत्पुण्यञ्च कारयेत् स तत्पुण्यफलं कोटि गुणमाप्नोत् संशयम् शृणुवक्षे पितुः स्तोत्रं विष्णवे ब्राह्मणोदितं नाभि पद्मोद्भवो येन तुष्टाव पितरं सतां नमः पित्रे जन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्ठिने सर्वतीर्थावलोकाय करुणासागराय च नमः सदाशुतोषाय शिवरूपाय ते नमः सदा पराद्धक्षम्यिणे सुखाय सुखदाय च दुर्लभं मानुषमिदं येन लं मया वपुः सम्भवनीयं धर्मार्थे तस्मै पित्रे नमो नमः तीर्थस्नानं तपोहोमं जपादि यस्य दर्शनम् महागुरुश्च पितरे तस्मै पित्रे नमो नमः यस्य प्रणामस्तवनात् कोटिसपितृतर्पणम् अश्वमेधशतैस्तुल्यं तस्मै पित्रे नमो नमः इदं स्तोत्रं पितुः पुण्यं यः पठेत् प्रयतो नरः प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञातादिवाञ्छितं गुरून्वद महाभाग वेदव्यास जगद्गुरु गुरूणां तारतम्यञ्च कस्मात् किं फलमुच्यते माता पिता गुरुश्रेयान् ज्येष्ठभ्राता पितामह श्वशुरो मातुलश्चैव तथा मातामहः स्मृतः पितुर्ज्येष्ठो कनिष्ठश्च भ्राता ज्येष्ठ निजस्वसा पितुश्वशा जनन्याश्च स्वशा गुरुजना स्मृता पत्न्यः पितामहादीना तथैव गुरवः स्मृताः एतेषु हि पिता श्रेयान् गुरुरेव महागुरुः पिता धर्मः पिता स्वर्गः पिता हि परमं तपः पितरि प्रीतिमापन्ने प्रीयन्ते सर्वदेवता पिता यस्य क्वचित् दृष्टो न तस्य कस्यचिद् गतिः जपो दानं तपो होमः स्नानं तीर्थक्रियाविधिः अनुतापः पितुस्तीव्रं विषं दहति यं सुतं जपादिविफलं तत्र दक्षित्यजीववत् पित्तार्थे पुण्यकर्माणि कुर्यात् सर्वाणि सत्सुतः तेनाननुमतोऽप्येवं कुर्वन्नेवावशीदते यत्नातो पितरं यस्तु यत्पुण्यञ्च कारयेत् स तत्पुण्यफलं कोटि गुणमाप्नोत् संशयम् शृणुवक्षे पितुः स्तोत्रं विष्णवे ब्राह्मणोदितं
नाभिपद्मोद्भवो येन तुष्टाव पितरं सतां। नमः पितृजन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्ठिने सर्वतीर्थावलोकाय करुणासागराय च नमः सदाशुतोषाय शिवरूपाय ते नमः सदा पराद्धक्षम्मिणे सुखाय सुखदाय च दुर्लभं मानुषमिदं येन लं मया वपुः सम्भवनीयं धर्मार्थे तस्मै पित्रे नमो नमः तीर्थस्नानं तपोहोमं जपादि यस्य दर्शनम् महागुरुश्च पितरे तस्मै पित्रे नमो नमः यस्य प्रणामस्तवनात् कोटिसपितृतर्पणम् अश्वमेधशतैस्तुल्यं तस्मै पित्रे नमो नमः इदं स्तोत्रं पितुः पुण्यं यः पठेत् प्रयतो नरः प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञातादिवाञ्छितम् गुरून्वद महाभाग वेदव्यास जगद्गुरु गुरूणां तारतम्यञ्च कस्मात् किं फलमुच्यते माता पिता गुरुश्रेयान् ज्येष्ठभ्राता पितामहः श्वशुरो मातुलश्चैव तथा मातामहः स्मृतः पितुर्ज्येष्ठो कनिष्ठश्च भ्राता ज्येष्ठो निजस्वसा पितुश्वशा जनन्याश्च स्वशा गुरुजना स्मृता पत्न्यः पितामहादीना तथैव गुरवः स्मृताः एतेषु हि पिता श्रेयान् गुरुरेव महागुरुः पिता धर्मः पिता स्वर्गः पिता हि परमं तपः पितरि प्रीतिमापन्ने प्रीयन्ते सर्वदेवता पिता यस्य क्वचित् दृष्टो न तस्य कस्यचिद् गतिः जपो दानं तपो होमः स्नानं तीर्थक्रियाविधिः अनुतापः पितुस्तीव्रं विषं दहति यं सुतं जपादिविफलं तत्र दक्षित्यजीववत् पित्तर्थे पुण्यकर्माणि कुर्यात् सर्वाणि सत्सुतः तेनाननुमतोऽप्येवं कुर्वन्नेवावशीदते यत्नातो पितरं यस्तु कियत्पुण्यञ्च कारयेत् स तत्पुण्यफलं कोटि गुणमाप्नोत् संशयम् शृणु वक्ष्ये पितुः स्तोत्रं विष्णवे ब्राह्मणोदितं नाभिपद्मोद्भवो येन तुष्टाव पितरं सतां नमः पित्रे जन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्ठिने सर्वतीर्थावलोकाय करुणासागराय च नमः सदाशुतोषाय शिवरूपाय ते नमः सदा पराद्धक्षम्मिणे सुखाय सुखदाय च दुर्लभं मानुषमिदं येन लं मया वपुः सम्भवनीयं धर्मार्थे तस्मै पित्रे नमो नमः तीर्थस्नानं तपोहोमं जपादि यस्य दर्शनम् महागुरुश्च पितरे तस्मै पित्रे नमो नमः यस्य प्रणामस्तवनात् कोटिसपितृतर्पणम् अश्वमेधशतैस्तुल्यं तस्मै पित्रे नमो नमः इदं स्तोत्रं पितुः पुण्यं यः पठेत् प्रयतो नरः प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञातादिवाञ्छितम् गुरून्वद महाभाग वेदव्यास जगद्गुरु गुरूणां तारतम्यञ्च कस्मात् किं फलमुच्यते माता पिता गुरुश्रेयान् ज्येष्ठभ्राता पितामहः श्वशुरो मातुलश्चैव तथा मातामहः स्मृतः
पितुर्ज्येष्ठौ कनिष्ठश्च भ्राता ज्येष्ठो निजस्वसा पितुष्वशा जनन्याश्च स्वशा गुरुजना स्मृता पत्न्यः पितामहादीना तथैव गुरवः स्मृताः एतेषु हि पिता श्रेयान् गुरुरेव महागुरुः पिता धर्मः पिता स्वर्गः पिता हि परमं तपः पितरि प्रीतिमापन्ने प्रीयन्ते सर्वदेवता पिता यस्य क्वचित् दृष्टो न तस्य कस्यचिद् गतिः जपो दानं तपो होमः स्नानं तीर्थक्रियाविधिः अनुतापः पितुस्तीव्रं विषं दहति यं सुतं जपादिविफलं तत्र दक्षित्यजीववत् पित्तार्थे पुण्यकर्माणि कुर्यात् सर्वाणि सत्सुतः तेनाननुमतोऽप्येवं कुर्वन्नेवावशीदते यत्नातो पितरं यस्तु यत्पुण्यञ्च कारयेत् स तत्पुण्यफलं कोटि गुणमाप्नोत् संशयम् शृणुवक्षे पितुः स्तोत्रं विष्णवे ब्राह्मणोदितं नाभिपद्मोद्भवो येन तुष्टाव पितरं सतां नमः पित्रे जन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्ठिने सर्वतीर्थावलोकाय करुणासागराय च नमः सदाशुतोषाय शिवरूपाय ते नमः सदा पराद्धक्षम्यिणे सुखाय सुखदाय च दुर्लभं मानुषमिदं येन लं मया वपुः सम्भवनीयं धर्मार्थे तस्मै पित्रे नमो नमः तीर्थस्नानं तपोहोमं जपादि यस्य दर्शनम् महागुरुश्च पितरे तस्मै पित्रे नमो नमः यस्य प्रणामस्तवनात् कोटिसपितृतर्पणम् अश्वमेधशतैस्तुल्यं तस्मै पित्रे नमो नमः इदं स्तोत्रं पितुः पुण्यं यः पठेत् प्रयतो नरः प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञातादिवाञ्छितं गुरून्वद महाभाग वेदव्यास जगद्गुरु गुरूणां तारतम्यञ्च कस्मात् किं फलमुच्यते माता पिता गुरुश्रेयान् ज्येष्ठभ्राता पितामहः श्वशुरो मातुलश्चैव तथा मातामहः स्मृतः पितुर्ज्येष्ठौ कनिष्ठश्च भ्राता ज्येष्ठो निजस्वसा पितुष्वशा जनन्याश्च स्वशा गुरुजना स्मृता पत्न्यः पितामहादीना तथैव गुरवः स्मृताः एतेषु हि पिता श्रेयान् गुरुरेव महागुरुः पिता धर्मः पिता स्वर्गः पिता हि परमं तपः पितरि प्रीतिमापन्ने प्रीयन्ते सर्वदेवता पिता यस्य क्वचित् दृष्टो न तस्य कस्यचिद् गतिः जपो दानं तपो होमः स्नानं तीर्थक्रियाविधिः अनुतापः पितुस्तीव्रं विषं दहति यं सुतं जपादिविफलं तत्र दक्षित्यजीववत् पित्तार्थे पुण्यकर्माणि कुर्यात् सर्वाणि सत्सुतः तेनाननुमतोऽप्येवं कुर्वन्नेवावशीदते यत्नातो पितरं यस्तु यत्पुण्यञ्च कारयेत् स तत्पुण्यफलं कोटि गुणमाप्नोत् संशयम् शृणुवक्षे पितुः स्तोत्रं विष्णवे ब्राह्मणोदितं नाभिपद्मोद्भवो येन तुष्टाव पितरं सतां नमः पित्रे जन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्ठिने सर्वतीर्थावलोकाय करुणासागराय च
नमः सदाशुतोषाय शिवरूपाय ते नमः सदा पराद्धक्षम्मिणे सुखाय सुखदाय च दुर्लभं मानुषमिदं येन लं मया वपुः सम्भवनीयं धर्मार्थे तस्मै पित्रे नमो नमः तीर्थस्नानं तपोहोमं जपादीयस्य दर्शनम् महागुरुश्च पितरे तस्मै पित्रे नमो नमः यस्य प्रणामस्तवनात् कोटिशः पितृतर्पणम् अश्वमेधशतैस्तुल्यं तस्मै पित्रे नमो नमः इदं स्तोत्रं पितुः पुण्यं यः पठेत् प्रयतो नरः प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञातादिवाञ्छितम् गुरून्वद महाभाग वेदव्यास जगद्गुरु गुरूणां तारतम्यञ्च कस्मात् किं फलमुच्यते माता पिता गुरुश्रेयान् ज्येष्ठभ्राता पितामहः श्वशुरो मातुलश्चैव तथा मातामहः स्मृतः पितुर्ज्येष्ठो कनिष्ठश्च भ्राता ज्येष्ठो निजस्वसा पितुश्वशा जनन्याश्च स्वशा गुरुजना स्मृता पत्न्यः पितामहादीना तथैव गुरवः स्मृताः एतेषु हि पिता श्रेयान् गुरुरेव महागुरुः पिता धर्मः पिता स्वर्गः पिता हि परमं तपः पितरि प्रीतिमापन्ने प्रीयन्ते सर्वदेवता पिता यस्य क्वचित् दृष्टो न तस्य कस्यचिद् गतिः जपो दानं तपो होमः स्नानं तीर्थक्रियाविधिः अनुतापः पितुस्तीव्रं विषं दहति यं सुतं जपादिविफलं तत्र दक्षित्यजीववत् पित्तर्थे पुण्यकर्माणि कुर्यात् सर्वाणि सत्सुतः तेनाननुमतोऽप्येवं कुर्वन्नेवावशीदते यत्नातो पितरं यस्तु कियत्पुण्यञ्च कारयेत् स तत्पुण्यफलं कोटि गुणमाप्नोत् संशयम् शृणु वक्षे पितुः स्तोत्रं विष्णवे ब्राह्मणोदितं नाभि पद्मोद्भवो येन तुष्टाव पितरं सतां नमः पित्रे जन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्ठिने सर्वतीर्थावलोकाय करुणासागराय च नमः सदाशुतोषाय शिवरूपाय ते नमः सदा पराद्धक्षम्मिणे सुखाय सुखदाय च दुर्लभं मानुषमिदं येन लं मया वपुः सम्भवनीयं धर्मार्थे तस्मै पित्रे नमो नमः तीर्थस्नानं तपोहोमं जपादीयस्य दर्शनम् महागुरुश्च पितरे तस्मै पित्रे नमो नमः यस्य प्रणामस्तवनात् कोटिशः पितृतर्पणम् अश्वमेधशतैस्तुल्यं तस्मै पित्रे नमो नमः इदं स्तोत्रं पितुः पुण्यं यः पठेत् प्रयतो नरः प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञातादिवाञ्छितम् गुरून्वद महाभाग वेदव्यास जगद्गुरु गुरूणां तारतम्यञ्च कस्मात् किं फलमुच्यते माता पिता गुरुश्रेयान् ज्येष्ठभ्राता पितामहः श्वशुरो मातुलश्चैव तथा मातामहः स्मृतः पितुर्ज्येष्ठो कनिष्ठश्च भ्राता ज्येष्ठो निजस्वसा पितुश्वशा जनन्याश्च स्वशा गुरुजना स्मृता पत्न्यः पितामहादीना तथैव गुरवः स्मृताः एतेषु हि पिता श्रेयान् गुरुरेव महागुरुः पिता धर्मः पिता स्वर्गः
पिता हि परमं तपः पितरि प्रीतिमापन्ने प्रीयन्ते सर्वदेवता पिता यस्य क्वचित् दृष्टो न तस्य कस्यचिद् गतिः जपो दानं तपो होमः स्नानं तीर्थक्रियाविधिः अनुतापः पितुस्तीव्रं विषं दहति यं सुतं जपादिविफलं तत्र दक्षित्यजीववत् पित्तार्थे पुण्यकर्माणि कुर्यात् सर्वाणि सत्सुतः तेनाननुमतोऽप्येवं कुर्वन्नेवावशीदते यत्नातो पितरं यस्तु यत्पुण्यञ्च कारयेत् स तत्पुण्यफलं कोटि गुणमाप्नोत् संशयम् शृणु वक्षे पितुः स्तोत्रं विष्णवे ब्राह्मणोदितं नाभि पद्मोद्भवो येन तुष्टाव पितरं सतां नमः पित्रे जन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्ठिने सर्वतीर्थावलोकाय करुणासागराय च नमः सदाशुतोषाय शिवरूपाय ते नमः सदा पराद्धक्षम्यिणे सुखाय सुखदाय च दुर्लभं मानुषमिदं येन लं मया वपुः सम्भवनीयं धर्मार्थे तस्मै पित्रे नमो नमः तीर्थस्नानं तपोहोमं जपादि यस्य दर्शनम् महागुरुश्च पितरे तस्मै पित्रे नमो नमः यस्य प्रणामस्तवनात् कोटिसपितृतर्पणम् अश्वमेधशतैस्तुल्यं तस्मै पित्रे नमो नमः इदं स्तोत्रं पितुः पुण्यं यः पठेत् प्रयतो नरः प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञातादिवाञ्छितम् गुरून्वद महाभाग वेदव्यास जगद्गुरु गुरूणां तारतम्यञ्च कस्मात् किं फलमुच्यते माता पिता गुरुश्रेयान् ज्येष्ठभ्राता पितामहः श्वशुरो मातुलश्चैव तथा मातामहः स्मृतः पितुर्ज्येष्ठो कनिष्ठश्च भ्राता ज्येष्ठो निजस्वसा पितुः स्वसा जनन्याश्च स्वसा गुरुजना स्मृता पत्न्यः पितामहादीना तथैव गुरवः स्मृताः एतेषु हि पिता श्रेयान् गुरुरेव महागुरुः पिता धर्मः पिता स्वर्गः पिता हि परमं तपः पितरि प्रीतिमापन्ने प्रीयन्ते सर्वदेवता पिता यस्य क्वचित् दृष्टो न तस्य कस्यचिद् गतिः जपो दानं तपो होमः स्नानं तीर्थक्रियाविधिः अनुतापः पितुस्तीव्रं विषं दहति यं सुतं जपादिविफलं तत्र दक्षित्यजीववत् पित्तार्थे पुण्यकर्माणि कुर्यात् सर्वाणि सत्सुतः तेनाननुमतोऽप्येवं कुर्वन्नेवावशीदते यत्नातो पितरं यस्तु यत्पुण्यञ्च कारयेत् स तत्पुण्यफलं कोटि गुणमाप्नोत् संशयम् शृणु वक्षे पितुः स्तोत्रं विष्णवे ब्राह्मणोदितं नाभि पद्मोद्भवो येन तुष्टाव पितरं सतां नमः पित्रे जन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्ठिने सर्वतीर्थावलोकाय करुणासागराय च नमः सदाशुतोषाय शिवरूपाय ते नमः सदा पराद्धक्षम्यिणे सुखाय सुखदाय च दुर्लभं मानुषमिदं येन लं मया वपुः सम्भवनीयं धर्मार्थे तस्मै पित्रे नमो नमः तीर्थस्नानं तपोहोमं जपादि यस्य दर्शनम् महागुरुश्च
पितरे तस्मै पित्रे नमो नमः यस्य प्रणामस्तवनात् कोटिशः पितृतर्पणम् अश्वमेधशतैस्तुल्यं तस्मै पित्रे नमो नमः इदं स्तोत्रं पितुः पुण्यं यः पठेत् प्रयतो नरः प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञातादिवाञ्छितं गुरून्वद महाभाग वेदव्यास जगद्गुरु गुरूणां तारतम्यं च कस्मात् किं फलमुच्यते माता पिता गुरुश्रेयान् ज्येष्ठभ्राता पितामहः श्वशुरो मातुलश्चैव तथा मातामहः स्मृतः पितुर्ज्येष्ठो कनिष्ठश्च भ्राता ज्येष्ठो निजस्वसा पितुश्वशा जनन्याश्च स्वशा गुरुजना स्मृता पत्न्यः पितामहादीना तथैव गुरवः स्मृताः एतेषु हि पिता श्रेयान् गुरुरेव महागुरुः पिता धर्मः पिता स्वर्गः पिता हि परमं तपः पितरि प्रीतिमापन्ने प्रीयन्ते सर्वदेवता पिता यस्य क्वचित् दृष्टो न तस्य कस्यचिद् गतिः जपो दानं तपो होमः स्नानं तीर्थक्रियाविधिः अनुतापः पितुस्तीव्रं विषं दहति यं सुतं जपादिविफलं तत्र दक्षित्यजीववत् पित्तर्थे पुण्यकर्माणि कुर्यात् सर्वाणि सत्सुतः तेनाननुमतोऽप्येवं कुर्वन्नेवावशीदते यत्नातो पितरं यस्तु कियत्पुण्यं च कारयेत् स तत्पुण्यफलं कोटि गुणमाप्नोत् संशयम् शृणु वक्षे पितुः स्तोत्रं विष्णवे ब्राह्मणोदितं नाभि पद्मोद्भवो येन तुष्टाव पितरं सतां नमः पित्रे जन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्ठिने सर्वतीर्थावलोकाय करुणासागराय च नमः सदाशुतोषाय शिवरूपाय ते नमः सदा पराद्धक्षम्यिणे सुखाय सुखदाय च दुर्लभं मानुषमिदं येन लं मया वपुः सम्भवनीयं धर्मार्थे तस्मै पित्रे नमो नमः तीर्थस्नानं तपोहोमं जपादि यस्य दर्शनम् महागुरुश्च पितरे तस्मै पित्रे नमो नमः यस्य प्रणामस्तवनात् कोटिशः पितृतर्पणम् अश्वमेधशतैस्तुल्यं तस्मै पित्रे नमो नमः इदं स्तोत्रं पितुः पुण्यं यः पठेत् प्रयतो नरः प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञातादिवाञ्छितं गुरून्वद महाभाग वेदव्यास जगद्गुरु गुरूणां तारतम्यं च कस्मात् किं फलमुच्यते माता पिता गुरुश्रेयान् ज्येष्ठभ्राता पितामहः श्वशुरो मातुलश्चैव तथा मातामहः स्मृतः पितुर्ज्येष्ठो कनिष्ठश्च भ्राता ज्येष्ठो निजस्वसा पितुश्वशा जनन्याश्च स्वशा गुरुजना स्मृता पत्न्यः पितामहादीना तथैव गुरवः स्मृताः एतेषु हि पिता श्रेयान् गुरुरेव महागुरुः पिता धर्मः पिता स्वर्गः पिता हि परमं तपः पितरि प्रीतिमापन्ने प्रीयन्ते सर्वदेवता पिता यस्य क्वचित् दृष्टो न तस्य कस्यचिद् गतिः जपो दानं तपो होमः स्नानं तीर्थक्रियाविधिः अनुतापः पितुस्तीव्रं विषं दहति यं सुतं जपादिविफलं
तत्र दक्षित्यजीववत् पित्तार्थे पुण्यकर्माणि कुर्यात् सर्वाणि सत्सुतः तेनाननुमतोऽप्येवं कुर्वन्नेवावशीदते यत्नातो पितरं यस्तु यत्पुण्यञ्च कारयेत् स तत्पुण्यफलं कोटि गुणमाप्नोत् संशयम् शृणुवक्षे पितुः स्तोत्रं विष्णवे ब्राह्मणोदितं नाभिपद्मोद्भवो येन तुष्टाव पितरं सतां नमः पित्रे जन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्ठिने सर्वतीर्थावलोकाय करुणासागराय च नमः सदाशुतोषाय शिवरूपाय ते नमः सदा पराद्धक्षम्यिणे सुखाय सुखदाय च दुर्लभं मानुषमिदं येन लं मया वपुः सम्भवनीयं धर्मार्थे तस्मै पित्रे नमो नमः तीर्थस्नानं तपोहोमं जपादीयस्य दर्शनम् महागुरुश्च पितरे तस्मै पित्रे नमो नमः यस्य प्रणामस्तवनात् कोटिसपितृतर्पणम् अश्वमेधशतैस्तुल्यं तस्मै पित्रे नमो नमः इदं स्तोत्रं पितुः पुण्यं यः पठेत् प्रयतो नरः प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञातादिवाञ्छितं गुरून्वद महाभाग वेदव्यास जगद्गुरु गुरूणां तारतम्यञ्च कस्मात् किं फलमुच्यते माता पिता गुरुश्रेयान् ज्येष्ठभ्राता पितामहः श्वशुरो मातुलश्चैव तथा मातामहः स्मृतः पितुर्ज्येष्ठो कनिष्ठश्च भ्राता ज्येष्ठो निजस्वसा पितुः स्वसा जनन्याश्च स्वसा गुरुजना स्मृता पत्न्यः पितामहादीना तथैव गुरवः स्मृताः एतेषु हि पिता श्रेयान् गुरुरेव महागुरुः पिता धर्मः पिता स्वर्गः पिता हि परमं तपः पितरि प्रीतिमापन्ने प्रीयन्ते सर्वदेवता पिता यस्य क्वचित् दृष्टो न तस्य कस्यचिद् गतिः जपो दानं तपो होमः स्नानं तीर्थक्रियाविधिः अनुतापः पितुस्तीव्रं विषं दहति यं सुतं जपादिविफलं तत्र दक्षित्यजीववत् पित्तार्थे पुण्यकर्माणि कुर्यात् सर्वाणि सत्सुतः तेनाननुमतोऽप्येवं कुर्वन्नेवावशीदते यत्नातो पितरं यस्तु यत्पुण्यञ्च कारयेत् स तत्पुण्यफलं कोटि गुणमाप्नोत् संशयम् शृणुवक्षे पितुः स्तोत्रं विष्णवे ब्राह्मणोदितं नाभिपद्मोद्भवो येन तुष्टाव पितरं सतां नमः पित्रे जन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्ठिने सर्वतीर्थावलोकाय करुणासागराय च नमः सदाशुतोषाय शिवरूपाय ते नमः सदा पराद्धक्षम्यिणे सुखाय सुखदाय च दुर्लभं मानुषमिदं येन लं मया वपुः सम्भवनीयं धर्मार्थे तस्मै पित्रे नमो नमः तीर्थस्नानं तपोहोमं जपादीयस्य दर्शनम् महागुरुश्च पितरे तस्मै पित्रे नमो नमः यस्य प्रणामस्तवनात् कोटिसपितृतर्पणम् अश्वमेधशतैस्तुल्यं तस्मै पित्रे नमो नमः इदं स्तोत्रं पितुः पुण्यं यः पठेत् प्रयतो नरः प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात्
पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञातादिवाञ्छितं गुरून् वद महाभाग वेदव्यास जगद्गुरु गुरूणां तारतम्यं च कस्मात् किं फलमुच्यते माता पिता गुरुश्रेयान् ज्येष्ठभ्राता पितामहः श्वशुरो मातुलश्चैव तथा मातामहः स्मृतः पितुर्ज्येष्ठो कनिष्ठश्च भ्राता ज्येष्ठो निजस्वसा पितुश्वशा जनन्याश्च स्वशा गुरुजना स्मृता पत्न्यः पितामहादीना तथैव गुरवः स्मृताः एतेषु हि पिता श्रेयान् गुरुरेव महागुरुः पिता धर्मः पिता स्वर्गः पिता हि परमं तपः पितरि प्रीतिमापन्ने प्रीयन्ते सर्वदेवता पिता यस्य क्वचित् दृष्टो न तस्य कस्यचिद् गतिः जपो दानं तपो होमः स्नानं तीर्थक्रियाविधिः अनुतापः पितुस्तीव्रं विषं दहति यं सुतं जपादिविफलं तत्र दक्षित्यजीववत् पित्तार्थे पुण्यकर्माणि कुर्यात् सर्वाणि सत्सुतः तेनाननुमतोऽप्येवं कुर्वन्नेवावशीदते यत्नातो पितरं यस्तु कियत्पुण्यं च कारयेत् स तत्पुण्यफलं कोटि गुणमाप्नोत् संशयम् शृणुवक्षे पितुः स्तोत्रं विष्णुवे ब्राह्मणोदितं नाभि पद्मोद्भवो येन तुष्टाव पितरं सतां नमः पित्रे जन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्ठिने सर्वतीर्थावलोकाय करुणासागराय च नमः सदाशुतोषाय शिवरूपाय ते नमः सदा पराद्धक्षम्यिणे सुखाय सुखदाय च दुर्लभं मानुषमिदं येन लं मया वपुः सम्भवनीयं धर्मार्थे तस्मै पित्रे नमो नमः तीर्थस्नानं तपोहोमं जपादि यस्य दर्शनम् महागुरुश्च पितरे तस्मै पित्रे नमो नमः यस्य प्रणामस्तवनात् कोटिशः पितृतर्पणम् अश्वमेधशतैस्तुल्यं तस्मै पित्रे नमो नमः इदं स्तोत्रं पितुः पुण्यं यः पठेत् प्रयतो नरः प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञातादिवाञ्छितं गुरून् वद महाभाग वेदव्यास जगद्गुरु गुरूणां तारतम्यं च कस्मात् किं फलमुच्यते माता पिता गुरुश्रेयान् ज्येष्ठभ्राता पितामहः श्वशुरो मातुलश्चैव तथा मातामहः स्मृतः पितुर्ज्येष्ठो कनिष्ठश्च भ्राता ज्येष्ठो निजस्वसा पितुश्वशा जनन्याश्च स्वशा गुरुजना स्मृता पत्न्यः पितामहादीना तथैव गुरवः स्मृताः एतेषु हि पिता श्रेयान् गुरुरेव महागुरुः पिता धर्मः पिता स्वर्गः पिता हि परमं तपः पितरि प्रीतिमापन्ने प्रीयन्ते सर्वदेवता पिता यस्य क्वचित् दृष्टो न तस्य कस्यचिद् गतिः जपो दानं तपो होमः स्नानं तीर्थक्रियाविधिः अनुतापः पितुस्तीव्रं विषं दहति यं सुतं जपादिविफलं तत्र दक्षित्यजीववत् पित्तार्थे पुण्यकर्माणि कुर्यात् सर्वाणि सत्सुतः तेनाननुमतोऽप्येवं कुर्वन्नेवावशीदते यत्नातो पितरं यस्तु कियत्पुण्यं च कारयेत् स तत्पुण्यफलं कोटि गुणमाप्नोत् संशयम् शृणुवक्षे पितुः स्तोत्रं
विष्णवे ब्राह्मणोदितं नाभिपद्मोद्भवो येन तुष्टाव पितरं सतां नमः पित्रे जन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्ठिने सर्वतीर्थावलोकाय करुणासागराय च नमः सदाशुतोषाय शिवरूपाय ते नमः सदा पराद्धक्षम्यिणे सुखाय सुखदाय च दुर्लभं मानुषमिदं येन लं मया वपुः सम्भवनीयं धर्मार्थे तस्मै पित्रे नमो नमः तीर्थस्नानं तपोहोमं जपादीयस्य दर्शनं महागुरुश्च पितरे तस्मै पित्रे नमो नमः यस्य प्रणामस्तवनात् कोटिसपितृतर्पणम् अश्वमेधशतैस्तुल्यं तस्मै पित्रे नमो नमः इदं स्तोत्रं पितुः पुण्यं यः पठेत् प्रयतो नरः प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञातादिवाञ्छितं गुरून्वद महाभाग वेदव्यास जगद्गुरु गुरूणां तारतम्यञ्च कस्मात् किं फलमुच्यते माता पिता गुरुश्रेयान् ज्येष्ठभ्राता पितामहः श्वशुरो मातुलश्चैव तथा मातामहः स्मृतः पितुर्ज्येष्ठो कनिष्ठश्च भ्राता ज्येष्ठो निजस्वसा पितुः स्वसा जनन्याश्च स्वसा गुरुजना स्मृता पत्न्यः पितामहादीना तथैव गुरवः स्मृताः एतेषु हि पिता श्रेयान् गुरुरेव महागुरुः पिता धर्मः पिता स्वर्गः पिता हि परमं तपः पितरि प्रीतिमापन्ने प्रीयन्ते सर्वदेवता पिता यस्य क्वचित् दृष्टो न तस्य कस्यचिद् गतिः जपो दानं तपो होमः स्नानं तीर्थक्रियाविधिः अनुतापः पितुस्तीव्रं विषं दहति यं सुतं जपादिविफलं तत्र दक्षित्यजीववत् पित्तर्थे पुण्यकर्माणि कुर्यात् सर्वाणि सत्सुतः तेनाननुमतोऽप्येवं कुर्वन्नेवावसीदते यत्नातो पितरं यस्तु यत्पुण्यञ्च कारयेत् स तत्पुण्यफलं कोटि गुणमाप्नोत् संशयं शृणु वक्ष्ये पितुः स्तोत्रं विष्णवे ब्राह्मणोदितं नाभिपद्मोद्भवो येन तुष्टाव पितरं सतां नमः पित्रे जन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्ठिने सर्वतीर्थावलोकाय करुणासागराय च नमः सदाशुतोषाय शिवरूपाय ते नमः सदा पराद्धक्षम्यिणे सुखाय सुखदाय च दुर्लभं मानुषमिदं येन लं मया वपुः सम्भवनीयं धर्मार्थे तस्मै पित्रे नमो नमः तीर्थस्नानं तपोहोमं जपादीयस्य दर्शनं महागुरुश्च पितरे तस्मै पित्रे नमो नमः यस्य प्रणामस्तवनात् कोटिसपितृतर्पणम् अश्वमेधशतैस्तुल्यं तस्मै पित्रे नमो नमः इदं स्तोत्रं पितुः पुण्यं यः पठेत् प्रयतो नरः प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञातादिवाञ्छितं गुरून्वद महाभाग वेदव्यास जगद्गुरु गुरूणां तारतम्यञ्च कस्मात् किं फलमुच्यते माता पिता
तथा मातामहः स्मृतः। पितुर्ज्येष्ठौ कनिष्ठश्च भ्राता ज्येष्ठो निजस्वसा। पितुष्वशा जनन्याश्च स्वशा गुरुजना स्मृता। पत्न्यः पितामहादीना तथैव गुरवः स्मृताः। एतेषु हि पिता श्रेयान् गुरुरेव महागुरुः। पिता धर्मः पिता स्वर्गः पिता हि परमं तपः। पितरि प्रीतिमापन्ने प्रीयन्ते सर्वदेवता। पिता यस्य क्वचित् दृष्टो न तस्य कस्यचिद् गतिः। जपो दानं तपो होमः स्नानं तीर्थक्रियाविधिः। अनुतापः पितुस्तीव्रं विषं दहति यं सुतं। श्रुतं जपादिविफलं तत्र दक्षित्यजीववत्। पितर्थे पुण्यकर्माणि कुर्यात् सर्वाणि सत्सुतः। तेनाननुमतोऽप्येवं कुर्वन्नेवावशीदते। यत्नातो पितरं यस्तु कियत्पुण्यं च कारयेत् स तत्पुण्यफलं कोटि गुणमाप्नोत् संशयम्। शृणु वक्ष्ये पितुः स्तोत्रं विष्णवे ब्राह्मणोदितं। नाभि पद्मोद्भवो येन तुष्टाव पितरं सतां। नमः पित्रे जन्मदात्रे सर्वदेवमयाय च। सुखदाय प्रसन्नाय सुप्रीताय महात्मने। सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्ठिने। सर्वतीर्थावलोकाय करुणासागराय च। नमः सदाशुतोषाय शिवरूपाय ते नमः। सदा पराद्धक्षम्यिणे सुखाय सुखदाय च। दुर्लभं मानुषमिदं येन लं मया वपुः। सम्भवनीयं धर्मार्थे तस्मै पित्रे नमो नमः। तीर्थस्नानं तपोहोमं जपादि यस्य दर्शनम्। महागुरुश्च पितरे तस्मै पित्रे नमो नमः। यस्य प्रणामस्तवनात् कोटिशः पितृतर्पणम्। अश्वमेधशतैस्तुल्यं तस्मै पित्रे नमो नमः। इदं स्तोत्रं पितुः पुण्यं यः पठेत् प्रयतो नरः। प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च। स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञातादिवाञ्छितम्।